तस्मानुपतिष्ठुतैतो अयं मुहूर्तस्तु मुहूर्तोऽस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन्द्रियं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र श्रीविजयो भूतध्रुवाणि तुम्मतिर्मम स्मृते सकलकल्याण संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अपेप्सितार्थसिद्धोऽस्तु ते आचम्य प्राणायाम्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः त्रिविक्रमशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः ब्रह्मर्षि परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे योगः भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलात् वायव्यदेशे कृष्णा तदङ्गकलशाराधनं करिष्ये कलशस्य मुखे विष्णुः कंठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृता इक्षौ दुसागराः सर्वे पञ्चगङ्गाः प्रकीर्तिताः आपो वा इदगुं सर्वाभो भूर्भुवस्सुवरापो कलशोदकेन पूजाद्रव्यमूर्तये नमः स्नानं समर्पयामि वस्त्रं समर्पयामि गन्धद्वारान्दुराधरिषां नित्यपुष्टाङ्करेषिणीं परिमलद्रव्याणि समर्पयामि पुष्पैः पूजयामि ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः परिमलपत्रपुष्पाणि संदर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि मदसंयोधानेति एकदा ब्रह्मण उपहरति एकदैव यजमानायुस्तेजो ददाति श्रीमन्महागणाधिपतये नमः दिव्यकर्पूरमङ्गलनीराजनदीपं दर्शयामि रक्षां धारयामि गणेश भगवान् की जय विघ्नेश्वर भगवान् की जय समर्पयामि मनस्సులోని ప్రదక్షిణ చేసుకోండి యాని కాని పాపాని జన్మాంతరకృతాని పాప సంభవః రాయమాదేవ శరణాగత వత్సల అన్యథా శరణం ఏకదంతం భక్తానాం ఏకదంతం ఉపాస్మహే ప్రార్థన నమస్కారాన్ సమర్పయామి యత్పురుషం వ్రతం వస్సవావృణో శరభాయ ఋషిబంధవే ओम बृहत्सामक्षत्रभृद्वृद्धवृष्टियं दृष्टुभोजश्रुभितमुग्रवीरं रक्षाबन्धनमुहूर्तस्सु मुहूर्तोऽस्तु अस्मिन् सरस्वती दृष्टोमकं सेतापरुष्टियाम् अभिक्रियावरदुहे विदस्तयार्ये चपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं या फलनीर्या फलास्माकं पुरस्ताद्विसेमतस्सृजो वेन आवह सबुद्धिया उमास्य विष्टास्वस्योऽनुश्रिवः ओम भूर्भुवस्वः ब्रह्माणमावाहयामि दक्षिणकलशे लक्ष्मी नारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः अरुन्धदेवशिष्टाभ्यां नमः सीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो देवताभ्यो नमः कुलदेवताभ्यो नमः गृहदेवताभ्यो नमः मंडपदेवताभ्यो नमः प्रधानदेवतायै श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी महासरस्वत्यै नमो नमः सर्वाभ्यो देवताभ्यो नमः अवनिकृतजानुमण्डलः कमलमुकुलसदृशमञ्जलिं शिरस्यादाय सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सवितानस्वद सर्वदा सवितानो रासदान् दीर्घमायुः नवो नवो भवति जायमानोऽह्नाङ्केतुर्सामेत्यग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रमास्त्रति दीर्घमायुः आपहुन्दन्तु किञ्चित् किञ्चित् उदकन्निनयति दीर्घमायुरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अभिनवस्तु बृहस्पति सर्वगणकृतस्तये
स्वस्तय आदित्यासो भवन्तु नः आदित्योदयनीयः पथ्यैवेद स्वस्त्या प्रयन्ति पथ्यां स्वस्तिमभ्युद्यन्ति स्वस्त्यै वेद प्रयन्ति स्वस्त्युद्यन्ति स्वस्त्युद्यन्ति स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टाः संवत्सरिन् अमृतग्गु स्वस्ति अनंడి मह्यं वृद्धिकर्मणे अभ्युदयकर्मणे श्री महासरस्वती पूजा सहित यागकर्मणे महाजनान् नमः कुर्वाणाय आशीर्वचनम् अपेक्षमाणाय आयुष्मते स्वस्ति स्वस्ति भवन्तो ब्रुवन्तु आयुष्मते स्वस्ति ओम स्वस्ति भवन्तो ब्रुवन्तु ओम स्वस्ति ओम रुद्ध्यामस्तोमं शनियामवाजमानो मन्त्रं सरदे बृहस्पति प्रसूतास्तानो मुञ्चन्वगोहसः सहिरत्नानि दाशुषे सुवारिसस्ते जमानो हविर्भिः अहेडमानो वरुणेह बोधिरुषगो समान आयु प्रमोषीः अस्मिन् कलशे वरुणमावाहयामि ॐ ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विषीमतस्वरुचो यामि वायव्ये ज्वालामुखवेदानं पूजयामि अष्टदलेषु ब्राह्मीं पूजयामि माहेश्वरीं पूजयामि कौमारीं पूजयामि वाराहीं पूजयामि इंद्राणीं पूजयामि चामुण्डां पूजयामि चण्डिकां पूजयामि सिद्धाङ्गभैरवं पूजयामि गुरुभैरवं पूजयामि ॐ गृहावै प्रतिष्ठा सूक्तं तत्प्रतिष्ठितमया वाचा शमस्तम् अग्निन्दूतमृणीमहे होतारं विश्ववेदिकम् अस्य यज्ञस्य सुकृतं तद्रुद्राय प्रचेतसे मेघट्टमायितुभ्यसे भोचे मशुद्धमगुं हृदयवाजस्य सन्दते अप्सु मे सोमो ब्रवीत् गन्धर्विश्वानि भेषजा अग्निं च विश्वशम्भुम् आपश्च विश्ववेदिः गौरीर्मायुधजा दक्षते एकपदे द्विपदी सा चतुष्पदी सप्तापदे नवपदे भूषे सहस्राक्षरापरमेभ्यो ॐ भूर्भुवस्वयामि पूजयामि मम मे वर्णशुलेहमध्याचमृणयामि वामवस्युराजके वरुणाय नमः वरुणमावाहयामि ॐ तव वायुस्पदे त्वष्टभ्यामादरद्भुताय नमः ऊर्ध्वपुरुषमावाहयामि योनापदे भवानुक्षरामावाहयामि ॐ ब्रह्म ॐ नमः अनन्तमावाहयामि ॐ ब्रह्मादेवानां पदवैष्णवेनां ऋषिविप्राणां वैश्वभृगानां शेनागृध्राणां दुस्सतिर्वणानां सोमपवित्रमच्चे तिरे भन्नो ब्रह्मणे नमः ब्रह्माणमावाहयामि स्वाहा ॐ स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा आदित्याय नवग्रहेभ्यो नमः दाणिमीफलबीजापुरफले लक्ष्मीरासस्यां वीरयामासगोसुजामसे मानवयुगंसे जातवे लोकामसंपुरुषनिजगतो अभिप्रदज्ञानगरिष्यामा परिपातया दिव्यकर्पूरमङ्गलनीराजनदीपं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि रक्षां धारयामि नमस्कार చేసుకోండి అందరూ పాదు సరస్వతి భగవతి నిశ్శేషజాడ్యాపః त्रैलोक्येतु प्रैवलबले कीर्तिते देववृन्दैः भक्तानन्दप्रदात्रि प्रजपितसकलाभीष्टसिद्धिप्रमोदे मातर्मातर्नमस्ते मनसि विचरितं भावयाम्यात्मरूपे श्रीमहासरस्वती श्रीमहासरस्वत्यै नमः ध्यायामि ध्यानं समर्पयामि विकनिकाय सुपूजनसद्रवैः सकलबोधनभावसमुज्ज्वलैः विकनिताखिलवाद्यरवाद्यभिर्जननि जागृहि सत्वरम् श्रीमहासरस्वत्यै नमः श्रीमहासरस्वत्यै नमः रत्नमण्डपं समर्पयामि घणन् मनोज्ञ आवाहयामि भवसागरतारणार्थं कारुण्यपूर्णशुभवीक्षणलालसोऽहं श्रीमहासरस्वत्यै नमः आवाहयामि मणिमयरुचिरं यप्रांशुतूलप्रतिष्ठा
हरितकनकपीठे काम्यसन्धानकर्त्री भगवद्रमण्ये नमः वितानं समर्पयामि अद्यानवद्यकुसुमाञ्जलिर्जलन्ध्री प्रक्षालने मलकाङ्गकलिन्दजाभ्यः चाम्पेय पात्रकदपाद्यमनुग्रहाय भक्तार्थिभञ्जन विकस्वरमानसाब्जे श्री महासरस्वत्यै नमः पालारविन्दयोः पाद्यं समर्पयामि परिमलमिलिताम्बूर्णपात्रे कुसुमयवसुगन्धसरसपाद्यैः कनककलशनिर्गतार्घ्यमद्य परमम् इमं पुरीकुरुष्वमादः श्री महासरस्वत्यै नमः हस्तेष्वर्थ्यं समर्पयामि अमलैरमलैरनल्पशीतैः अतुलैर्वारिगणैरमोघरुच्यैः करपङ्करुहस्थितानुकूलैः श्री महासरस्वत्यै नमः अभ्यञ्जनं समर्पयामि मातश्चन्दनतैलपङ्कजनजः पूर्णाहिताराहिताः त्वत्केशाः परमबलावहैरुष्णोदकैः सादरं स्वीकुर्वम्ब शरीरमार्दवकृते संवासितोद्वर्तनं श्री महासरस्वत्यै नमः उद्वर्तनं समर्पयामि चन्द्रगुंहसः आप्यायस्वतमेदुदे विश्वदस्सो मरुष्ण्यं भवावाजस्य सङ्गते सन्देपयागुं समयन्तु वाजाः संवृष्ण्यान्यभिमादिशाः आप्यायमानो अमृताय सोमदिविश्ववागुस्युक्तमानधिश्वा आप्याय समलिन्दम सोम विश्वाभिरूपं श्री महासरस्वत्यै नमः पयस्नानं समर्पयामि दधिक्रावण्णोऽकार्षं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणः शिदार्षतो आदधिक्राश्रवसा पञ्चकृष्टिः सूर्यैव ज्योतिषापस्तदाना सहस्रसाश्रदशा वाज्यर्वा पुनक्तुमध्वासनिमावजातु शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्वविदोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः धृतस्नानं समर्पयामि ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्येर्णः सन्तोषधीः मधुनक्तमदोषसि मधुमत्पार्थिवगुम्रजः मधुज्यौरस्तनः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्येर्गावो भवन्तु नः यन्मधुनो मधव्यं परमन्नाद्यं वीर्यं येनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादो मधव्योऽस्मानि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय ननाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपिभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्री महासरस्वत्यै नमः मधुस्नानं समर्पयामि ॐ ताशर्करा भवन्तच्छर्कराणागुं शर्करत्वं वज्रो वै शर्कराः पशुजन्यशर्कराभिरग्निं परिविनोति वज्रेणैवास्मै पशून् परिगृह्णाति पशुकामस्य स्वादुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय सवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायमे मधुमाङ्गदाभ्यः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म अस्तु हव्याः फलनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्तु गुंहसः सहिरत्नानि दाशुषे सुवादिसविदाभकः तं भागं चित्रमीमहे श्री महासरस्वत्यै नमः फलोदकस्नानं समर्पयामि ॐ जातवेदसैं कर्मफलेषु जुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुदरसिदरसे नमः अग्ने त्वं पारयाणं यो अस्मान् वस्तुभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायनयाय धियोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षि अग्ने अत्रिवन्नदागुणानो अस्माकं बोध्यमितरत्नोषिकमीड्यो अध्वरेषु तनाच्यहोदानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमाय जस्व गोसर्जुष्टमयुजोनिषत्तन्तवेन्द्रविष्णोरणसञ्चरेम आगस्य पृष्ठमभि संवसारो वैष्णवीन् लोकैहमादयन्ता आत्यायनाय विद्महे कन्याकुमारी धरणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्दशतां
मांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासां चिरसाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवकुन्दले लभतां श्रीमहासरस्वत्यै नमः स्तोत्रीयमवीतं समर्पयामि रत्नच्छदयत्रस्थगितोद्यद्वृद्धप्रभासपदकञ्जे नूतनजीवल्पलक्षादिमय पादुके गृहाणपरे श्रीमहासरस्वत्यै नमः दिव्यपादुके समर्पयामि सरोजादासीने सरसरसि स्नानकलने पदामोदामोदप्रचुररुचितैलानुलपने शिरोजातस्निग्धप्रसवरचनाबन्धविधिना परिप्लाव्यानन्दे स्थिरकरुणया मामोपरे श्रीमहासरस्वत्यै नमः केशपाशबन्धनं समर्पयामि रत्नाक्षतान् रत्नसंयत्नरक्षितान् भक्त्यार्पितान् श्रीगुरुष्वाम्बसम्भृतान् श्रीमहासरस्वत्यै नमः अक्षतान् समर्पयामि आर्द्रान्तरमहोत्सेके आर्ये आर्यकुटुम्बिनि हरिद्राञ्चित सर्वाङ्गे हरिद्राधार्यतां त्वया श्रीमहासरस्वत्यै नमः हरिद्राचूर्णं समर्पयामि भक्तार्तिशमनाभियामृतसेचनार्तिहरणोद्योगक्रियाशीलिनि देवी प्रस्नमेतदर्पितमुरीकुर्वं सर्वेश्वरि श्रीमहासरस्वत्यै नमः सुगन्धपरिमलद्रव्याणि समर्पयामि सीमन्ते सिन्दूर पूजयामि ओम विश्वजनन्यै नमः उदरं पूजयामि ओम स्मृत्यै नमः नाभिं पूजयामि ओम धृत्यै नमः स्तनौ पूजयामि ओम बुद्ध्यै नमः वक्षः पूजयामि ओम जरायै नमः कण्ठं पूजयामि ओम पुष्टे नमः वक्त्रं पूजयामि ओम तुष्टे नमः जिह्वकं पूजयामि ओम काञ्चे नमः नासिकां पूजयामि ओम शान्ते नमः चक्षुषे पूजयामि ओम विद्यायै नमः भ्रूमध्यं पूजयामि ओम श्रियै नमः ललाटं पूजयामि ओम गत्यै नमः कुन्तलं पूजयामि ओम विश्ववीयाय नमः मुखं पूजयामि ओम क्षमाय नमः शिरः पूजयामि उत्तिष्ठ हे वाणी उत्तिष्ठ हंसिनी ध्वजे उत्तिष्ठ ब्रह्मणो राज्ञी त्रैलोक्यं मङ्गलं कुरु जागृहि त्वं महादेवी जागृहि त्वं सरस्वती जागृहि त्वं चतुर्वेदी लोकरक्षाविधिं कुरु लोकाः सर्वे शुचाम्बोधौ निमग्नास्तान् समुद्धर ओम नित्योत्कंठ विनिर्मग्नाय नमः ओम नित्योत्कर्षानुमलिने नमः ओम नित्योपासन संप्रेताय नमः ओम नित्योद्धत्य विनाशिन्ये नमः ओम नित्यानपायिनी मात्रे नमः ओम नित्यतेजस्वरूपिणे नमः ओम निरूढात्मीय सिद्धान्ताय नमः ओम निरूढ प्रतिकारिणे नमः ओम निरूपित परब्रह्मणे नमः ओम निरूपित पराध्याय नमः ओम निर्वण्य बलसंयुताय नमः ओम निराधाराय नमः ओम निरुद्धारये नमः ओम निर्व्योः परिचारिणे नमः ओम निर्धारिणे नमः ओम निर्जलिने नमः ओम निर्जीवद्राकृताय नमः ओम निर्जन्यापनिर्मग्नाय नमः ओम निर्यतिक्रमतोषिण्ये नमः ओम निर्विकल्पाय नमः ओम निराकल्पाय नमः ओम निर्नायनपरायणे नमः ओम निर्दयासुनिर्हाराय नमः ओम निर्दारितदृष्ट्याय नमः निर्लावनाय नमः ओम निर्निद्रकर्णापाङ्गाय नमः ओम निर्निद्रासुरपूजिताय नमः ओम निर्निद्रमहिमोपेताय नमः ओम निर्निद्राग्रवक्ष्मणे नमः ओम निर्भरार्ये विक्रान्ताय नमः ओम निर्भरामोरगर्भिताय नमः
ओम निर्भरानंदसिंहाय नमः ओम निर्भराष्टवैभवाय नमः ओम निर्भरानंदसमध्वंसिने नमः ओम निर्भरालोकलोचनाय नमः ओम निर्भरात्मीयमहिताय नमः ओम निर्भराजान्तमण्डिताय नमः ओम निर्भस्तदुराचाराय नमः ओम निर्भस्तधराताय नमः ओम निर्भस्तमनस्तापाय नमः ओम निर्भस्तजलोन्मदाय नमः ओम निर्भस्तदाग्निसन्दोहाय नमः ओम निर्भिन्नाज्ञानतामसाय नमः ओम निर्भिन्नविषमालोकाय नमः ओम निर्भिन्नविषमायुधाय नमः ओम निर्भिन्नकण्टकालिकाय नमः ओम निर्भिन्नाखिलकल्मषाय नमः ओम निर्मलालोचनारूपाय नमः ओम निर्मलात्मसमोदिन्ये नमः ओम निर्मलादित्यरूपाय नमः ओम निर्मलामलकालिने नमः ओम निर्मलाय नमः नीलरेक्षणाय नमः ओम निर्मलोपक्रमानन्दाय नमः ओम निर्मलोन्नतभूमिकाय नमः ओम निर्मलोनाथसिद्धान्ताय नमः ओम निर्मलोद्बुद्धमानसाय नमः ओम निर्मलोद्बोधस्ताय नमः ओम निर्मलोनाथाय नमः ओम निर्मलप्रतिक्रियाय नमः ओम निर्मलप्रतिसर्गाध्याय नमः ओम निर्मलप्रतिवादिमलस्थालिकान्विताय नमः ओम निर्मलस्थानमोदनाय नमः ओम निर्मलस्थालिकीमालाय नमः ओम निर्मलस्फुरणोद्यताय नमः ओम निर्मलस्मरणामोदाय नमः ओम निर्मलस्फूर्तिमण्डिताय नमः ओम निर्मलस्मास्तकर्माय नमः ओम निर्मलस्मृतिदाधराय नमः ओम निर्मलश्रुतिसंवेद्याय नमः ओम निर्मलश्रोत्रभूषणाय नमः ओम निर्मलश्रोत्रियप्रीताय नमः ओम निर्मलश्रोत्रकर्मिणे नमः ओम निर्मलश्लाघनीयाख्याय नमः ओम निर्मलश्रीलसंविताय नमः ओम निर्मलश्लोकशुश्लोकाय नमः ओम निर्मलाहारिकप्रियाय ओम निर्मिमेश्वरभुवनाय नमः ओम निर्मिमेश्वरगोपालाय नमः ओम निर्मिमेश्वरकालिन्ये नमः ओम निर्मिमेश्वरप्रभारामाय नमः ओम निर्मिमेश्वरजलाशयाय नमः ओम निर्मुक्तलोकसंसाङ्गाय नमः ओम निर्मुक्तात्मीयभावनाय नमः ओम निर्मुक्तपक्षपातदृशे नमः ओम निर्मुक्ताखिलवत्मनाय नमः व्याजान्तसिंहास्ये नमः ओम निर्व्यपोहपराश्रयाय नमः ओम निर्व्याजकरुणापूर्णाय नमः ओम निर्व्याजाचितपोषिणे नमः ओम निर्वाचितुराचाराय नमः ओम निर्वाचितुरत्ययाय नमः ओम निर्वचितसुराभीष्टाय नमः ओम निर्वचितकलावल्ली नमः ओम निर्वचितरहस्कार्याय नमः ओम निर्वचितपरोत्सुकाय नमः ओम निर्वाणाय नमः ओम निर्विशेषाय नमः ओम निर्विशिष्टफलोन्मुखाय नमः ओम निर्विशाय नमः ओम निर्विशेषगिरि नमः ओम निरहङ्काररूपिणे निर्महीधराय नमः ओम निःश्रेयसप्रमोदज्ञाय नमः ओम निश्चेष्टाकरणप्रभाय नमः ओम निश्चलाकरप्रीताय नमः ओम निश्चलाकावगम्ये नमः ओम निषङ्गिफलसंयुताय नमः ओम निषिद्धकमनारातये नमः ओम निषिद्धपददूरिण्ये नमः ओम निषेध्यमानज्ञानधे नमः ओम निषेध्यफलदायिन्ये नमः ओम निश्चलाय नमः ओम निश्चलाधीनाय नमः ओम निश्चलाधीननिश्चिताय नमः ओम निष्कृताय नमः ओम निष्कृतामोददायिन्ये नमः ओम निष्कृताय नमः ओम निष्कृतालापाय नमः ओम निष्कृतालोकमण्डिताय नमः ओम निष्णात्ये नमः ओम नित्यनिर्मात्ये नमः ओम निस्सहायविहारिण्ये नमः ओम निहतासुरसन्दोहाय नमः ओम निहतामरदुर्मदाय नमः ओम निह्नवाखिलदुर्मायाय नमः ओम निह्नवार्थाक्षिणादिन्ये नमः ओम निकामकामाय नमः ओम निष्कामाय ओम निक्षिप्तशेषमाधुर्याय नमः ओम निक्षिप्तव्याजनिन्दनाय नमः ओम निक्षिप्तस्मरारूढाय नमः ओम निक्षिप्तसकलायुधाय नमः ओम निक्षिप्तवाग्वाणयुक्ताय नादानाय नमः ओम निक्षिप्तगमनादृताय नमः ओम निक्षिप्तविसर्गानन्दाय नमः ओम निक्षिप्तस्पर्शरूपिण्ये नमः ओम निक्षिप्तशब्दसञ्जाताय नमः ओम निक्षिप्तरसगन्धिने नमः ओम निक्षिप्तरूपसौभाग्याय नमः ओम निक्षिप्तेन्द्रियवैभवाय नमः ओम निखिलावर्तनैश्वर्याय नमः ओम निखिलाय नमः ओम निखिलेश्वर्ये नमः ओम निखिलान्तक्ये नमः ओम निखिलसृष्टिसन्धात्रे नमः ओम निखिलस्थितिकालिन्ये नमः ओम निखिलप्रलयानन्दाय नमः ओम निखिलागाधवैभवाय नमः ओम निखिलाचार्ये नमः ओम निखिलार्थस्वरूपिण्ये नमः ओम निखिलाद्भुतनिर्मात्रे नमः ओम निखिलाश्चर्यकालिन्ये नमः ओम निखिलामूलाय नमः ओम निखिलोपेक्षितस्थिराय नमः ओम निखिलव्याधिसंहर्त्रे नमः निखिलान्मिकदर्शिने नमः ओम निखिलाद्वैतरूपाय नमः ओम निखिलाख्यानपूजिताय नमः ओम निखिलार्णवगम्भीराय नमः ओम निखिलापस्वरूपिण्ये नमः ओम निखिलतीर्थादिशक्ताय नमः निखिलाविष्णुतस्थितये नमः ओम निखिलोत्कलिकारूढाय नमः ओम निखिलोदीर्णवैभवाय नमः ओम निखिलोद्गीतसंस्कृत्याय नमः ओम निखिलोद्दण्डदण्डिने नमः ओम निखिलोद्दिष्टसत्कार्याय नमः ओम निखिलोद्रावलोकक्षमाय नमः
ఓం నిఖిలావష్టభ్రఫలాంతర్మూలాయ నమః ఓం నిఖిలాద్యవపోషిణే నమః ఓం నిఖిలాహిర్బుద్ధిరూపాయ నమః ఓం నిఖిలాస్త్రయోగినే నమః ఓం నిఖిలాంతర్యసుగ్రాఖ్యే నమః ఓం నిఖిలాకర్ణీయాఖ్యాయ నమః ఓం నిఖిలాచార్యపోషిణే నమః ఓం నిఖిలాచ్ఛాదనామోదాయ నమః ఓం నిఖిలాచోదనప్రియాయ నమః ఓం నిఖిలాజ్ఞాపనశ్రేష్ఠాయ నమః ఓం నిఖిలాతోపదోరిణే నమః ఓం నిఖిలాతంకవిధ్వంసినే నమః ఓం నిఖిలాచారచారిణే నమః ఓం నిఖిలాతోజ్యసుశ్రావిణే నమః ఓం నిఖిలాజ్ఞాననాశినే నమః ఓం నిఖిలాదాయ సంపూర్ణాయ నమః నిఖిలారోగ్యభైషజ్యాయ నమః ఓం నిఖిలాలాస్యదాయినే నమః ఓం నిఖిలాలంబవిమోక్షే నమః ఓం నిఖిలాలస్య మధ్యమే నమః ఓం నిఖిలాయ నమః ఓం నిఖిలావాక్యదేవతాయ నమః ఓం నిఖిలాస్తవనాశీనాయ నమః ఓం నిఖిలాస్తిక్యపోషిణే నమః ఓం నిర్జరాయ నమః ఓం నిర్జీవరాయ నమః ఓం నిర్జ్యాయ నమః ఓం నిగూఢాయ ఓం నిరుద్ధకామసందోహాయ నమః ఓం నిరుద్ధక్రోధదారుణాయ నమః ఓం నిరుద్ధలోభసమ్మూఢాయ నమః ఓం నిరుద్ధాతమోహదాయ నమః ఓం నిరుద్ధమత్తరానికాయ నమః వైకృతాయ నమః ఓం నిరుద్ధాశ్లీలసంవాదాయ నమః ఓం నిరుద్ధాయుష్యఘాతనాయ నమః ఓం నిరుద్ధసజ్జనాఘాతాయ నమః ఓం నిరుద్ధకృపణాయుధాయ నమః ఓం నిరుద్ధకృత్యాదిష్క్రీడాయ నమః ఓం నిరుద్ధక్రౌర్యతామి. वीर्याजनो गृहे लक्ष्मीराजस्यामुखेतयामास गुंसृजामसि श्रीमहासरस्वत्यै नमः. पञ्चार्तिक्यं दर्शयार्तिहरैः कनककलशपुष्पस्तैः धूर्ततिमिरसंहरणैरार्तिक्यं कल्पयामि जगदम्ब. हिरण्यपात्रं मधोः पूर्णं ददाति पदव्योधानेति एकथा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो ददाति. जगदम्बा महासरस्वती माता की अविरासञ्जुहोतना यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा प्रकृत्तिकाभिरपि संवसानः अग्निर्नो देवस्वविदे ददातु. श्रीमहासरस्वत्यै नमः. नक्षत्रार्तिक्यं दर्शयामि. जगदम्बा महासरस्वती माता की जय. मानसा मोदकरान् सुलभ्यान् तत्प्रीते देवी निवेदयामि. श्रीमहासरस्वत्यै नमः. महानैवेद्यं समर्पयामि. कवोष्टकैर्वक्रसुपाणिपादान् विशोध्य गण्डूषकवारिदध्यः जगज्जनामोदकरप्रसन्नमुखाम्बुजे स्वाचमनं गृहाण. श्रीमहासरस्वत्यै नमः. आचमनीयं समर्पयामि. कुशीरमूलैरधिवासितं जलं बृहस्पजाम्बूरदपात्रसंभृतं पटप्रपूतं सुरगाङ्गसङ्गतं प्रपीयतां मातरजीर्णमोचनं. श्रीमहासरस्वत्यै नमः. पानीयं समर्पयामि. द्राक्षाक्षौत्रगणारिकेलकदलीजम्बीरनारङ्गसत् कूष्माण्डाम्रकदाडिमामलकसद्वर्गाणि पक्वामृता पूर्णस्वादिरसोचितानि ऋतुकालोल्लाससम्भावितान्याशासं वर्धसत्फलानि सततं भक्त्याप्याम्यम्बिके. श्रीमहासरस्वत्यै नमः. फलानि समर्पयामि. हिरण्यशुभ्रैश्चामरैर्मीजयामि. श्रीमहासरस्वत्यै नमः. चामराभ्यां बीजयामि. शङ्के सन्दर्शनोत्सुक्यधरप्रचारे विष्णुस्वरूपं मुकुरुहे भगवति ब्रह्मेन्दुशोभायितं प्राज्याज्यामृतवत्सर्वाङ्गरोचिस्वरूपार्तिक्यं परिकल्पयामि सुरालापस्वरामोदितम्. जय जयलु पाडरे मल्लेला माललतो जाजी विरजाजुलतो जगदेका मातनु कोलची जयाहारतुलु वरे जय जयलु पाडरे कुन्नगा देविकी पशुपूलु अद्दरे कुमिकी पशुपूलु अद्दरे कल्याण गौरी देविकी गंधालु पूयरे गाजुलु वेयरे मल्लेల మాలలతో జాజి విరజాజులతో జగదేకా మాతను కలసి జయహారతులు వరదమ్మకు చామంతి మా
కమలమాలలతో జాజి విరజాజులతో జగదేక మాతను కొలిచి జయహారతులు వరే జయ జయను పాడరే ఓంకార లలితాదేవికి ఒడివి పాడరే జయ జయను పాడరే దివ్య కర్పూర మంగళ నీరాజన దీపం దర్శయామి నీరాజనానంతరం శుద్ధాచమనీయం సమర్పయామి రక్షాన్ ధారయామి జగదంబా మహాసరస్వతి మాతా కీ జయ నమస్తే జగజ్జీవజాలార్తి దూరే నమస్తే సమస్తాః సంహారకర్త్రి నమస్తే సమస్తాదివాజా భవాద్యే పునస్తే నమః సర్వకళ్యాణదాత్రి శ్రీ మహాసరస్వత్యై నమః నమస్కారాన్ సమర్పయామి హనుమవలిసుదేవో రత్నకళ్యాణయుక్తో మణిరజసుభూషా భూర్ధస్నిగ్ధరూపః సుబ్బరిజసుహేషానందితానందముద్రో భగవద్సుభయానే దత్తయేనం సమర్పయామి విదరజుగైఃకైతం విదతవిదానద్వయం వ్రజసమేతం విదరజక్రజదుష్టేజరం సమర్పయామి జగదంబ శ్రీ మహాసరస్వత్యై నమః రథం సమర్పయామి ఆరకూటకవచైశ్వరక్షిత